इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वेतालः। प्रधानमन्त्री नरेन्द्र मोदी जनेभ्यः कथितवान् आगामिनं बापू वर्यस्य जन्मोत्सवम् अथ पर्वोत्सवम् उद्दिश्य जनाः वोकल फॉर लोकल अभियानं प्रवर्धयन्तु। अद्य मन की बात इति कार्यक्रमे जनैः साकं स्वीय विचारान् संभिवाजयन् प्रधानमन्त्री उक्त वक्तव्यं प्रकाशितवान्। तेन कथितं यत् जनैः स्वदेशोत्पादनानि खादी हस्तनिर्मित वस्तूनि अन्यापि चापि स्वदेशे निर्मितानि वस्तूनि अवश्यं क्रेतव्यानि। प्रधानमन्त्रिणा पर्वकाले प्लास्टिक इति सुकृदुपयुज्यमानस्य अभिघट्यपद्रस्य प्रयोगं नैव करणार्थं जनाः प्रोक्ताः। चण्डीगढ़ विमानपत्तनस्थलस्य अधुना शहीद भगत सिंहत्वेन नाम परिवर्तनम् अवलम्ब्य अपि प्रधानमन्त्रिणा प्रसन्नता प्रकटिता। केन्द्रीय संचारः अथ सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः उक्तवान् यत् प्रशासनं द्विवर्षाभ्यन्तरे एव देशे 5G सेवा समारप्स्यते। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अवादीत् यत् राजनैतिक प्रयत्नेषु अपि च अन्ताराष्ट्रिय सहयोगे विश्वासः अति आवश्यकः अस्ति। भारतं संयुक्तराष्ट्र सुरक्षा परिषदः स्थायी सदस्यतां प्राप्तवत् इति निधाय रूसदेशस्य विदेशमन्त्री सर्गी लवरोव अद्य भारतं प्रशंसितवान्। अपि च तृतीया अन्तिमा च T20 अन्ताराष्ट्रिय क्रिकेट स्पर्धा अद्य सायं हैदराबादे भारत ऑस्ट्रेलिया देशयोर्मध्ये भविष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। अतः सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी जनेभ्यः कथितवान् आगामिनं बापू वर्यस्य जन्मोत्सवम् अथ पर्वोत्सवम् उद्दिश्य जनाः वोकल फॉर लोकल अभियानं प्रवर्धयन्तु। प्रधानमन्त्री अद्य मन की बात इति कार्यक्रमे जनैः साकं स्वीय विचारान् संभिव्याजयति स्म। तेन कथितं यत् जनैः स्वदेशोत्पादनानि खादी हस्तनिर्मित वस्तूनि अन्यानि चापि स्वदेशे निर्मितानि वस्तूनि अवश्यं क्रेतव्यानि। प्रधानमन्त्री उक्तवान् यत् देशे पर्वोत्सव कालः प्रचलति। अथ श्वः नवरात्रेः प्रथम दिवसः अस्ति, यदा मातुः शैलपुत्र्याः पूजार्चना विधास्यते। एतादृक उत्सवैः सहैव समबद्धः अस्ति लोकल फॉर वोकल संकल्पः। अत्रान्तरे प्रधानमन्त्रिणा प्लास्टिक इति सुकृदुपयुज्यमानस्य अभिघट्य पदार्थस्य प्रयोगं नैव करणार्थं जनाः प्रोक्ताः। तेन कथितं यत् प्लास्टिक निर्मितानि वस्तूनि पर्यावरणं प्रदूषयन्ति, अतः पर्वकाले एतस्य उपयोगः अस्माभिः न कर्तव्यः। प्रधानमन्त्री कथितवान् यत् अद्य दीनदयाल उपाध्याय वर्यस्य जन्म वर्षपूर्तिः अस्ति। अथ सः महान् मानवतावादी विचारकः, भारतस्य महान् पुत्रः च आसीत्। श्रीमोदी स्वतन्त्रता सेनानी भगत सिंह वर्यस्य जन्मदिवसम् अपि स्मृतवान्। यद्धि आगामिनि सेप्टेम्बर मासिके 28 दिनांके परिपालयिष्यते। चण्डीगढ़ विमानपत्तन स्थलस्य अधुना शहीद भगत सिंहत्वेन नाम परिवर्तनम् अवलम्ब्य प्रधानमन्त्रिणा प्रसन्नता प्रकटिता। सममेव सः उक्तवान् यत् जलवायु परिवर्तन समस्या जनजीवनाय एका वृहत्तमा समस्या अस्ति। अतः यथासम्भवं देशस्य समुद्रतटानां स्वच्छतायै अस्माभिः प्रयतितव्यम्। अत्रान्ते मोदीवर्येण सेप्टेम्बर 23 दिनांके परिपालितः सांकेतिक भाषा दिवसः संस्मृतः।
अथ देशे सांकेतिक भाषां प्रति जागरूकतायाः वर्धनाय तेन बलं प्रदत्तम्। केन्द्रीय संचारः अथ सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः उक्तवान् यत् प्रशासनं द्विवर्षाभ्यन्तरे एव 5G इति अन्तर्जाल सेवायाः उपलम्भनार्थं कृतसंकल्पम् अस्ति। तेन विज्ञापितं यत् देशे त्वरा एव 5G सेवा समारप्स्यते। तदर्थं 3 लक्ष कोटि धनराशेः निवेशः करिष्यते। अश्विनी वैष्णवः अद्य आयुष्मान भारत प्रधानमंत्री आरोग्य योजनायाः 4 वर्ष पूर्तिम् अभिलक्ष्य आयोजिते समारोहे सम्भाषते स्म। आयुष्मान भारत डिजिटल मिशन इत्यभियानस्य 1 वर्षात्मकं कार्यान्वयनम् उद्दिश्य अपि 2 दिनात्मकः एषः मन्थन कार्यक्रमः आयोजितः आसीत्। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एयर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमंत्री डॉ सुब्रह्मण्यम जयशंकरः अवादीत् यत् राजनैतिक प्रयत्नेष् अपि च अन्ताराष्ट्रिय सहयोगे विश्वासः अति आवश्यकः अस्ति। गतरात्रौ न्यूयॉर्के संयुक्त राष्ट्र महासभायाः 77वें अधिवेशने त्रेन पोक्तं यत् विश्वशान्त्याः कृते प्रगत्याः संवर्धनस्य मार्गस्य उद्घाटनम् अति आवश्यकम् अस्ति। डॉ जयशंकरः युक्रेन देशस्य विषये अवादीत् यत् भारतदेशः समस्यायाः शान्तिपूर्ण राजनैतिक समाधान पक्षे अस्ति। तेन एतदपि प्रोक्तं यत् श्री नरेन्द्र मोदी शंघाई सहयोग संगठनस्य शिखर सम्मेलने राष्ट्रपतिना व्लादिमीर पुतिनेन सह सम्भाषणे अवादीत् यत् भारतदेशः संघर्षं दृष्ट्वा चिन्तितोऽस्ति। तेन एतदपि प्रोक्तं यत् भारतदेशः सीम्नि आतंकवादस्य विरुद्धे कठोर नीत्याम् अचलं वर्तते। केन्द्रशासित प्रदेशे जम्मू कश्मीरे सैन्यबलानि कुपवाड़ा क्षेत्रस्य आरक्षिबलानि च मिलित्वा अद्य कुपवाड़ा जनपदस्य माछिल क्षेत्रे नियंत्रण रेखां निकषा 2 आतंकिनौ मारितवन्तौ। मृतक आतंकी जनानां अभिज्ञानं प्रचलति। मृतकानां पार्श्वतः भुषुण्डिद्वयं विस्फोटकादीनि च प्राप्तानि। भारतं संयुक्त राष्ट्र सुरक्षा परिषदः स्थायी सदस्यतां प्राप्तवत् इति निधाय रूसदेशस्य विदेशमंत्री सर्गी लवरोव अद्य भारतं प्रशंसितवान्। 77वां संयुक्त राष्ट्र सुरक्षा परिषदः संयुक्त सभां संबोधयन् रूस विदेशमंत्री उक्तवान् यत् सुरक्षा परिषद भूयोपि लोकतंत्रात्मिका स्यात्। यदि अफ्रीका एशिया लैटिन अमेरिका देशानां अत्र समावेशः भवेत्। तेन कथितं यत् विशेषतः भारत ब्राजील इति देशद्वयं महत्वपूर्णम् अन्ताराष्ट्रिय सहभागिनम् अस्ति। अतः एतयोः देशद्वयोः गणना सुरक्षा परिषदि स्थायी सदस्यत्वेन एव भवितव्या। फिलीपींस देशे तृतीय श्रेण्याः सामुद्रिक चक्रावतः नोरू इति देशस्य उत्तरीय भागं लुजोन क्षेत्रं प्रति तीव्रतया वर्धमानम् अस्ति। एतं ध्यात्वा प्रशासनं तटवर्तीय क्षेत्रस्य जनान् सुरक्षित स्थले प्रेषयति। तृतीया अन्तिमा च T20 अन्ताराष्ट्रिय क्रिकेट स्पर्धा अद्य हैदराबादे भारत ऑस्ट्रेलिया देशयोर्मध्ये भविष्यति। स्पर्धा 7 वादनतः आरप्स्यते। रोहित शर्मा भारतीय क्रिकेट दलस्य नेतृत्वं करिष्यति। इति वार्ताः।